सर्वज्ञ ऋषिरुत्क्रान्त सद्गुरुः आभाति परमव्योम्नि परिपूर्णकलानिधि लीलया कालमधिकं नीत्वान्ते स महाप्रभु निःस्वं वपुः समुत्सृज्य स्वं ब्रह्म वपुरास्थिता। ॐ श्री विद्याधिराजाय नमः। सर्वज्ञ ऋषिरुत्क्रान्त सद्गुरुः आभाति परमव्योम्नि परिपूर्णकलानिधि लीलया कालमधिकं नीत्वान्ते स महाप्रभु निःस्वं वपुः समुत्सृज्य स्वं ब्रह्म वपुरास्थिता। ॐ सर्वज्ञ ऋषिरुत्क्रान्त सद्गुरुः आभाति परमव्योम्नि परिपूर्णकलानिधि लीलया कालमधिकं नीत्वान्ते स महाप्रभु निःस्वं वपुः समुत्सृज्य स्वं ब्रह्म वपुरास्थिता। ॐ।